अथ पूर्वपीठिका शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्
लोकाध्यक्षं स्तुवन्नित्यं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो महद्ब्रह्म परमं यः परायणं परमं यः परायणम् पवित्राणां पवित्रं यो पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् मङ्गलानां च मङ्गलम् दैवतं देवतानां च दैवतं देवतानां च भूतानां यो व्ययः पिता भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि यतः सर्वाणि भूतानि भवन्त्यादियुगागमे भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये पुनरेव युगक्षये तस्य लोकप्रधानस्य तस्य लोकप्रधानस्य जगन्नाथस्य भूपते जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् शृणु पापभयापहम् यानि नामानि गौणानि यानि नामानि गौणानि विख्यातानि महात्मनः विख्यातानि महात्मनः ऋषिभिः परिगीतानि ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः भगवान् देवकीसुतः अमृतांशूद्भवो बीजम् अमृतांशूद्भवो बीजम् शक्तिर्देवकीनन्दनः शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् नमामि पुरुषोत्तमम् अथ पूर्वन्यासः अथ पूर्वन्यासः अस्य श्रीविष्णोर्दिव्य सहस्रनामस्तोत्रमहामन्त्रस्य अस्य श्रीर्विष्णोर्दिव्य सहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् अमृतांशूद्भवो भानुरिति बीजम् देवकीनन्दनः स्रष्टेति शक्तिः देवकीनन्दनः स्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः उद्भवक्षोभणो देव इति परमो मन्त्रः
शङ्खबृन्नन्दकी चक्रीति कीलकम् शङ्खबृन्नन्दकी चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे श्रीविष्णुसहस्रनामपारायण जपे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे श्रीविष्णुसहस्रनामपारायण जपे विनियोगः अथ ध्यानम् अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणि विलसत्सैकतैः मौक्तिकानाम् क्षीरोदन्वत्प्रदेशे शुचिमणि विलसत्सैकतैः मौक्तिकानाम् मालाक्लृप्तासनस्तः स्फटिकमणि निभैर्मौक्तिकैर्मण्डिताङ्गः मालाक्लृप्तासनस्थः स्फटिकमणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूष वर्षैः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिन गदाशङ्खपाणिर्मुकुन्दः आनन्दीनः पुनीयादरिनलिन गदाशङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभि वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे भूपादौ यस्य नाभिः वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगगो भोगिगन्धर्वदैत्यैः अन्तस्थं यस्य विश्वं सुरनरखगगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं सकिरीटकुण्डलं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं नमामि विष्णुं शिरसा चतुर्भुजम्
अथ स्तोत्रम् अथ स्तोत्रम् हरि ॐ हरि ॐ विश्वं विष्णुर्वषट्कारो विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा भूतभावनः पूतात्मा परमात्मा च पूतात्मा परमात्मा च मुक्तानां परमागतिः मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता योगो योगविदां नेता प्रधानपुरुषेश्वरः प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुः सर्वः शर्वः शिवस्थाणुः भूतादिर्निधिरव्ययः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः पुष्कराक्षो महास्वनः अनादिनिधनो धाता अनादिनिधनो धाता विधाता धातुरुत्तमः विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा विश्वकर्मा मनुस्त्वष्टा स्तविष्टः सविरो ध्रुवः स्तविष्ठः सविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः अनुत्तमो दुराधर्षः कृतघ्नः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा वृषा कपिरमेयात्मा सर्वयोगविनिसृतः सर्वयोगविनिसृतः वसुर्वसुमनाः सत्यः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः
रुद्रो बहुशिरा बभ्रुः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिश्रवाः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः अमृतः शाश्वतस्थाणुः वरारोहो महातपः वरारोहो महातपः सर्वगः सर्वविद्भानुः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुः भोजनं भोक्ता भ्राजिष्णुः भोजनं भोक्ता सहिष्णुर्जगदादिजः सहिष्णुर्जगदादिजः अनघो विजयो जेता अनघो विजयो जेता विश्वयोनिः पुनर्वसुः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः उपेन्द्रो वामनः प्रांशुः अमोघः शुचिरूर्जितः अमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वीरः माधवो मधुः अतीन्द्रियो महामायो अतीन्द्रियो महामायो महोत्साहो महाबलः महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी निमिषो निमिषः स्रग्वी वाचस्पतिरुधारिधीः वाचस्पतिरुधारिधीः अग्रणीर्ग्रामणीः श्रीमान् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अहः संवर्तको वह्निः अनिलो धरणीधरः अनिलो धरणीधरः
सुप्रसादः प्रसन्नात्मा सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः औषधं जगतः सेतुः सत्यधर्मपराक्रमः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः भूतभव्यभवन्नाथः पवनः पावनो नलः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो युगादिकृद्युगावर्तो नैकमायो महाशनः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वरदो वायुवाहनः वासुदेवो बृहद्भानुः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मी पद्मनिभीक्षणः पद्मनाभो रविन्दाक्षः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः
अतुलः शरभो भीमः अतुलः शरभो भीमः समयज्ञो हविर्हरिः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः विक्षरोरोहितो मार्गो विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः महीधरो महाभागो महीधरो महाभागो वेगवानमिताशनः वेगवानमिताशनः उद्भवक्षोभणो देवः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता करणं कारणं कर्ता विकर्ता गहनो गुहः विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो रामो विरामो विरजो मार्गो नेयो नयोनयः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो महाभोगो महाधनः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः अनिर्विण्णस्तविष्टो भूः धर्मयूपो महामखः धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः क्षमक्षामः समीहनः यज्ञयुज्यो महेज्यश्च यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो मनोहरो जितक्रोधो वीरबाहुर्विदारणः वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी स्वापनः स्ववशो व्यापी नैकात्मानैककर्मकृत् नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः विधाता कृतलक्षणः
गभस्तिनेमिः सत्त्वस्थः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः आदिदेवो महादेवो आदिदेवो महादेवो देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः शरीरी भूतभृद्भोक्ता शरीरी भूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमः सोमपो अमृतपः सोमः पुरुजित्पुरुसत्तमः पुरुजित्पुरुसत्तमः विनयोज्यः सत्यसन्धो विनयोज्यः सत्यसन्धो दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः महावराहो गोविन्दः सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः भगवान् भगहानन्दी भगवान् भगहानन्दी वनमाली हलायुधः वनमाली हलायुधः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुः सुधन्वाखण्डपरशुः दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासो दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः वाचस्पतिरयो निजः त्रिसामा सामगः साम त्रिसामा सामगः साम निर्वाणं भेषजम्भिषक् निर्वाणं भेषजम्बिषक् सन्न्यासकृच्छमः शान्तो सन्न्यासकृच्छमः शान्तो निष्ठाः शान्तिः परायणम् निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीपति श्रीमताम्बरः
श्रीदः श्रीश श्रीनिवासः श्रीदः श्रीश श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतः स्थिरः अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः विशोकः शोकनाशनः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः अनिरुद्धो प्रतिरतः प्रद्युम्नोऽमितविक्रमः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः केशवः केशिहा हरिः कामदेवः कामपालः कामदेवः कामपालः कामी कान्तः कृतागमः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महाक्रमो महाकर्मा महातेजा महोरगः महातेजा महोरगः महाक्रतुर्महायज्वा महाक्रतुर्महायज्वा महायज्ञो महाहविः महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तव्यस्तव प्रियस्तोत्रम् स्तुतिः स्तोतारणप्रियः स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो मनोजवस्तीर्थकरो वसुरेतावसुप्रदः वसुरेतावसुप्रदः वसुप्रदो वासुदेवो वसुप्रदो वासुदेवो वसुर्वसुमनाहविः वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सन्निवासः सुयामुनः भूतावासो वासुदेवः भूतावासो वासुदेवः सर्वासु निलयो नलः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः शतमूर्तिः शताननः
एको नैकः सवः कः किम् एको नैकः सवः कः किम् यत्तत्पदमनुत्तमम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो वीरः विषमः शून्यो घृताशीरचलश्चलः घृताशीरचलश्चलः अमानीमानदो मान्यो अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रज नैकशृङ्गो गदाग्रज चतुर्मूर्तिश्चतुर्बाहुः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहश्चतुर्गतिः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाह्रदो महागर्तो महाभूतो महानिधिः महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः पर्जन्यः पावनोऽनिलः अमृतांशो अमृतवपुः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थः न्यग्रोधोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सहस्रार्ची सप्तजिह्वः सप्तैधाः सप्तवाहनः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो अमूर्तिरनघो अचिन्त्यो भयकृद्भयनाशनः भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी भारभृत्कथितो योगी
योगीशः सर्वकामदः योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिताधमः दण्डो दमयिताधमः अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः सवितारविलोचनः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः लोकाधिष्ठानमद्भुतः सनातनतमः सनातनतमः कपिलः कपिरव्ययः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डलीचक्री अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीः अनन्तरूपोऽनन्तः श्रीः जितमन्युर्भयापहः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः अनादिः भूर्भुवो लक्ष्मीः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः जननो जनजन्मादिः भीमो भीमपराक्रमः भीमो भीमपराक्रमः आधारनिलयो धाता आधारनिलयो धाता पुष्पहासः प्रजागरः पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः जन्म मृत्युजरातिगः
भूर्भुवः स्वस्तुरुस्तारः भूर्भुवः स्वस्तुरुस्तारः सविता प्रपितामहः सविता प्रपितामहः यज्ञो यज्ञः पतिर्यज्वा यज्ञो यज्ञः पतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यग्नि यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो आत्मयोनिः स्वयं जातो वैखानः सामगायनः वैखानः सामगायनः देवकीनन्दनः स्रष्टा देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री शाङ्गधन्वा गदाधरः शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुः श्रीमान् नारायणो विष्णुः वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु ॐ तत्सत् ॐ तत्सत् इति श्रीमन्महाभारते इति श्रीमन्महाभारते श्रीभीष्मयुधिष्ठिरसंवादे श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम् श्रीविष्णोर्दिव्य सहस्रनाम स्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि विसर्गबिन्दुमात्राणि पदपादाक्षराणि च पदपादाक्षराणि च न्यूनातिचातिरिक्तानि न्यूनातिचातिरिक्तानि क्षमस्व पुरुषोत्तम क्षमस्व पुरुषोत्तम ॐ तत्सत् ॐ तत्सत् ॐ नारायणाय विद्महे ॐ नारायणाय विद्महे वासुदेवाय धीमहि वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् ॐ शान्तिः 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 ॐ शान्ति शान्ति शान्ति